मासस्य सप्तम दिनाङ्काभ्यन्तरे परीक्षा करणीया। तत् कदा इत्युक्तम् अस्माभिः परीक्षा? मया तु किमपि उक्तमस्ति खलु, भागः अपि उक्तः अस्ति खलु, दर्पणग्रन्थे कर्मपरिषदे इति उक्तम्। परश्वः खलु भवतु। वयमत्र स्मः। विषय्यभेदताद्रूप्यरञ्जनं विषयस्य रूपकं तत्त्रिदादित्य न्यूनत्वानुभयोक्तिभिः अयं हि झूर्जटिः साक्षात् येन दग्धाः पुरःक्षणात् अयमास्ते विना शम्भुस्तार्तीकं विलोचनं शम्भुर्विश्वमवत्यद्य स्वीकृत्य समदृष्टिताम्। विषयस्य विषय अभेदेन रंजनम वर्णनम अथवा विषय ताद्रूप्येण वर्णनम रूपकम ते जातम्। तत् अभेद रूपके ताद्रूप्य रूपके च पुनः त्रैविध्यम् उत्पद्यते। अधिकाभेद रूपकम, न्यूनाभेद रूपकम, अनुभयाभेद रूपकम। अधिकताद्रूप्य रूपकम, न्यूनताद्रूप्य रूपकम, अनुभयताद्रूप्य रूपकम त्रैविध्यम। ते षट् प्रकारा उक्ताः ते पूर्वं दृष्टमासीत्। एकैकशः वयं दृष्टवन्तः। अयं हि धूर्जटिः साक्षात् येन दग्धाः पुरः क्षणात् अयमास्ते विना शम्भुस्तार्तीकं विलोचनं शम्भुर्विश्वमवत्यद्य स्वीकृत्य समदृष्टिताम्। रूपके विभागः अस्माभिः एवं प्रदर्शितः आसीत्। रूपकं प्रथमम् अभेद रूपकं, ताद्रूप्य रूपकं विभागद्वयं प्रदर्शितं। तत्र पुनः विभागत्रयं भवति। इदानीं प्रथम अस्य समूहस्य दर्शयति। अभेदरूपकं नाम विषयः वर्णनीयः यः अस्ति तं विषयिणा साकम् अभेदेन वर्णयति। अभेदे भेदराहित्येन वर्णयति। मुखं चन्द्रः इत्यादि उदाहरणम्। ताद्रूप्यं नाम तादृशम् अन्यं कल्पयित्वा तेन साकं विषयस्य अभेदं वर्णयति इति भेदः। यथा मया उक्तम्, अयं दानी भूलोकस्य कामधेनुः। स्वर्गलोके काचित् कामधेनुः अस्ति, एषः कामधेनुः इति न उक्तं। तथा उच्यते चेत् अभेदरूपकमेव जातम्। एषः भूलोकस्थकामधेनुः इति उच्यते चेत् स्वर्गलोकस्थकामधेनुवत् कार्यं कुर्वाण अन्यकामधेनुः इति भवति। तद्रूप्य
ताद्रूप्यं तद्रूपता तत्सादृश्यं तत्सादृश्येन पुनः अभेदः उच्यते इति रूपकद्वयं वस्तुतः प्रधानतया तत्रापि वर्णनीयः यः विषयः अस्ति तत्र अधिकः उत्कर्षः दृश्यते चेत् अधिकाभेदरूपकम् उत्कर्षः न्यूनः दृश्यते चेत् न्यूनाभेदरूपकम् न्यूनता पुनः उत्कर्षश्च न दृश्यते चेत् अनुभयताद्रूपरूपम् तत् कथमिति इदानीं ज्ञायते प्रथममिदानीम् अनुभयताद्रूपरूपकं दर्शयति अयं हि धूर्जटिः साक्षात् येन दग्धाः पुरः क्षणात् अयं राजा यः अस्ति अयं साक्षात् धूर्जटिः शिवः एव किमर्थं येन पुरः दग्धाः तेन पुरनामकराक्षसाः प्रदग्धाः शिवेन एतेन राज्ञा शत्रूणां पुरः नगराणि पुरौ पुरः दग्धाः इति कृत्वा एतयोर्मध्ये इदानीम् उत्कर्षे आधिक्यं न्यूनत्वम् इत्यादिकं न अनुभूयते अग्रिमोदाहरणं यदस्ति अयमास्ते विनाशम्बुस्तार्कीकं विलोचनम् इत्यत्र न्यूनत्वम् अनुभूयते न्यूनत्वम् अयम् इति शब्देन उच्यमानः राजा अयं शम्भुः शिवः रूपकमेव खलु अयं शम्भुः रूपकमेव जातः अयं शम्भुः तृतीयं लोचनं विना अस्ति ओरिजिनल शम्भुः यः अस्ति शम्भुः वस्तुतः तृतीयलोचनमस्ति चेत् तस्य बलं वर्धते इदानीं स एव शम्भुः नृपरूपेण सम्प्रति दृश्यते किन्तु तृतीयं लोचनं तत्रैव स्वगेहे एव संस्थाप्य आगतम् तस्मात् तृतीयं लोचनं विना त्रुटिः जाता खलु राजभावेन दृश्यमानः साम्प्रतिकः यः शम्भुः अस्ति तस्य लोचनत्रयं नास्ति तृतीयं लोचनमस्ति चेत् संहारादिकार्यं करोति अग्नियुक्तं नेत्रं भवति तन्नास्ति अस्य इदानीं राजरूपेण यः शम्भुः वर्ण्यमानः अस्ति तस्य नेत्रत्रयं नास्ति तस्मात् वर्णनीयः यः राजा अस्ति तत्र किञ्चित् न्यूनाभेदरूपकम् शम्भुर्विश्वमवत्यज्य स्वीकृत्य समदृष्टिता इदानीम् एतमेव अंशं भङ्ग्यन्तरेण वर्णयति सम्यक् अस्ति अयम् इति स्वीकरणीयं प्राक् श्लोकतः अयं राजा अद्य अयं शम्भुः अद्य विश्वम् अवति लोकं रक्षति कथं किं कृत्वा समदृष्टित्वं स्वीकृत्य समानदर्शनं सर्वत्र स्वीकृत्य तारतम्यभावं त्यक्त्वा एवमेव समदृष्टित्वं स्वीकृत्य विश्वम् अवति अयं शम्भुः इति जातः अर्थात् यः शम्भुः कैलासे स्थितः स एव शम्भुः अयमिदानीं वस्तुतः अयं शम्भुः किन्तु एषः कैलासलोके किं कृतवान् विशिष्यमदृष्टित्वं स्वीकृत्य आसीत् 1 2 3 भवति खलु वैषम्यं
यदा दृष्टिः विषमा भवति तदा कार्यं सम्यक् न भवति। लोके तथा अस्माभिः दृश्यते। दृष्टिवैषम्येन कार्यं सम्यक् न भवति। दृष्टिसाम्यम् आवश्यकम्। इदानीं राजरूपेण वर्ण्यमानः शम्भुः अस्ति, अयं शम्भुः समदृष्टित्वं स्वीकृत्य लोकम् आवति। एषः सम्यक् कार्यं करोति। अन्यथा हिट्लर्वत् भवति, एकस्मिन् पक्षे एव स्थित्वा कार्यं करोति। वैषम्यात् दृष्टेः समदृष्टित्वं स्वीकृत्य लोकं रक्षति अयं शम्भुः, अयं राजा शम्भुः। तर्हि राजरूपेण वर्ण्यमानः यः शम्भुः अस्ति सः शम्भुः समदृष्टिमान् इति भवति। तस्मात् अत्र राजरूपेण दृश्यमाने शम्भौ अधिकोत्कर्षः दृश्यते। देवरूपेण दृश्यमाने शम्भौ न्यूनोत्कर्षः भवति। किमर्थं? दृष्टिवैषम्यात्। अधिकाभेदरूपकम्। तस्मात् क्रमशः दीक्षिते एवं प्रदत्तवान् अनुभयं कुत्रापि पार्थक्यं न भवति। पुनः न्यूनत्वं, न्यूनाभेदरूपकम्, अधिकाभेदरूपकम्। विषयः वर्णनीयः यः अस्ति तत्र किमपि परिवर्तनं न दृश्यते चेत् उत्कर्षे अनुभयाभेदरूपकम्। वर्णनीये विषये उत्कर्षदृष्ट्या किञ्चित् न्यूनत्वम् अनुभूयते चेत् न्यूनाभेदरूपकम्। वर्णनीयस्य अंशस्य उत्कर्षः आधिक्येन दृश्यते चेत् अधिकाभेदरूपकम्। इदानीम् अयं विभागः द्रष्टव्यः अस्ति तादृक्यरूपकः। तादृक्येपि अयमेव नयः भवति। अस्या मुखेन्दुना लब्धे नेत्रानन्दे किमिन्दुना। कश्चन जनः किं करोति स्म? नेत्रानन्दप्राप्त्यर्थं तदा तदा चन्द्रं पश्यति स्म। इदानीं किं जातं? तस्य भार्या एव काचित् जाता अस्ति, स विवाहितः। इदानीं सः कथयति अस्याः मुखेन्दुना लब्धे नेत्रानन्दे किमिन्दुना। अस्याः प्रियतमायाः मुखेन्दुना मुखचन्द्रेण नेत्रानन्दे लब्धे सति, नेत्रानन्दे प्राप्ते सति मम इन्दुना किं मम। ओरिजिनल चन्द्रः यः अस्ति तेन किं कार्यमस्ति मम? सः वेष्ट् इत्यर्थः न कृते। इदानीं यत्किञ्चित् आनन्दः आवश्यकश्चेत् कान्ता मुखदर्शनं न क्रियते, कान्ता मुखचन्द्रदर्शनं क्रियते। मुखेन्दुः इत्युक्तवान् खलु, अस्याः मुखेन्दुना नेत्रानन्दे लब्धे सति इन्दुना किम्? ओरिजिनल चन्द्रेण किं फलमस्ति? किं प्राप्तव्यमस्ति? तर्हि अत्र तादृक्यरूपकं स्पष्टतया दृश्यते खलु। मुखेन्दुः इन्दुः पृथक् वर्णितवान् शब्देन। तादृक्यमेतत्। अस्या मुखेन्दुना लब्धे नेत्रानन्दे किमिन्दुना। अन्यदुदाहरणं
साध्वीयम् अपरा लक्ष्मीः असुधा सागरोदिता। इयं साध्वी अपरा लक्ष्मी, एषा साध्वी अस्ति अन्या लक्ष्मीः किन्तु असुधा सागरोदिता। ओरिजिनल लक्ष्मी अस्ति सा सुधा सागरोदिता। सुधा नाम अमृतम्। सुधा सागरादुत्पन्ना अस्ति लक्ष्मी, सुधा समुद्रादुत्पन्ना। एषा साध्वी लक्ष्मी, अन्या लक्ष्मी किन्तु सुधा समुद्रतः न उत्पन्ना। असुधा सागरोदिता अपरा लक्ष्मी। तर्हि किं जातम्? ओरिजिनल लक्ष्मी अपरा अस्ति, एषा भिन्ना इति वर्णितम्। एषा अन्या लक्ष्मी, तादृक्यमेव आगतम्। अयं कलंकिनश्चन्द्रात् मुखचन्द्रोतिरिच्यते। अयं कलंकिनश्चन्द्रात् मुखचन्द्रोतिरिच्यते। कलंकी चंद्र आकाशे दृश्यमान, चंद्रे कलंकः दृश्यते। कलंकवान् कलंकी, कलंकिनः इत्यत्र पंचमी द्रष्टव्या। कलंकिनः चंद्रात्, कलंकयुक्तात् चंद्रादपि मुखचंद्रः अयम् अतिरिच्यते, अतिरिक्तो भवति, उत्कृष्टो भवति, विलक्षणो भवति। कलंकी चंद्रात् मुखचंद्रः अतिरिच्यते, विलक्षणो भवति। तेन किमुक्तं जातम्? ओरिजिनल चंद्रः यः अस्ति सः कलंकी, मुखचंद्रः यः अस्ति सः शुभ्र शुद्ध। तादृक्यरूपकमस्ति। अत्र पश्यामः, अयं कलंकिनश्चन्द्रात् मुखचन्द्रोतिरिच्यते। कलंकिचन्द्रापेक्षया मुखचन्द्रः अत्यन्तं विलक्षणः, अतिरिक्तः, भिन्नः। तर्हि ओरिजिनल चन्द्रः कलंकी अस्ति, किन्तु मुखचन्द्रः शुभ्रः इति कृत्वा वर्णनीयं मुखं यदस्ति तत्र एव आधिक्यं दृश्यते, उत्कर्षाधिक्यं दृश्यते, अधिकताद्रूप्यम्। मुखचन्द्रः श्रेष्ठः इति सम्पन्नं खलु अत्र। किमर्थं? कलङ्को नास्ति। कलङ्किनः चन्द्रात् मुखचन्द्रः अतिरिच्यते। मुखचन्द्रे सम्प्रति कलङ्कः अस्ति इति न वर्णितम्। कलङ्कशून्यः अयं पूर्णशुभ्रः। तस्मात् गुणोत्कर्षः दृश्यते मुखचन्द्रे, कलङ्किचन्द्रः पृथक् स्थितः। तस्मात् अधिकताद्रूप्यम्। तत्पृष्ठतः साध्वीयम् अपरा लक्ष्मीः असुधा सागरोदिता इति वाक्ये काचित् साध्वी वर्णनीया अस्ति। इयं साध्वी अपरा लक्ष्मीः इत्यत्र रूपकम्, ताद्रूप्यरूपकमस्ति। अन्या लक्ष्मी, ताद्रूप्यम्। एषा साध्वी लक्ष्मी इति न उक्तं। तथा उच्यते चेत् अभेदरूपकम्। अपरा लक्ष्मी इत्यनेन ज्ञायते ताद्रूप्यरूपकमेतत्। किन्तु ओरिजिनल लक्ष्मी आस्था सुधा सागरोदिता, अमृतसमुद्रादुत्पन्ना अस्ति। एषा तु तथा न, अमृतसमुद्रा न उत्पन्ना इति कारणात् मूललक्ष्मीतः
अस्याः किञ्चित् न्यूनत्वम्। अमृतसमुद्रादुत्पत्तिः अस्ति चेत् बहु सम्यक्। तस्मात् किं जातं, वर्णनीय साध्वीरूपलक्ष्मी या अस्ति तस्यां न्यूनोत्कर्षः न्यूनताद्रूप्यरूपः। तत्पृष्ठतः अस्ति अस्या मुखेन्दुना लब्धे नेत्रानन्देषु इन्दुना। अत्र नेत्रानन्दप्राप्त्यर्थं चन्द्रं पश्यन् यः आसीत् सः सम्प्रति कान्तायाः आस्यचन्द्रम् अवलोकते। मुखचन्द्रं पश्यति, कान्तायाः नेत्रानन्दः लभ्यते। नेत्रानन्दस्तु उभयत्र समानः। तस्मात् ओरिजिनल इंदुः मुखे इंदुः एतयोर्मध्ये न्यूनत्वाधिक्य तारतम्यं न अनुभूयते। ओरिजिनल चंद्रेण पूर्वं नेत्रानन्दः लभ्यमानः आसीत्। इदानीं कान्तायाः आस्यचन्द्रेण एव सः आनन्दः लभ्यते। नेत्रानन्दकारकत्वं द्वयोः समानत्वं। द्वयोः नाम कयोः? ओरिजिनल चन्द्रः मुखचन्द्रः। तस्मात् अनुभयं न्यूनाधिक्यता अनुभवः नास्ति। अनुभय तादृक्यरूपः। बहु स्पष्टमस्ति। मुखेन्दुः ओरिजिनल चन्द्र तादृक्यरूपः। द्वयोः किं कार्यमासीत्? नेत्रानन्दजनकत्वं। समानतया अस्ति। इदानीं कान्तायाः आस्यचन्द्रः लब्धः इति कारणात् सः चन्द्रः किमर्थम् इति सः पृच्छति। तावदेव। मम एतस्मात् किं नालिकातः जलं लभ्यते स्म, इतः परम् अस्मात् लभ्यते, एतस्मात् अहं स्वीकरोमि इदानीं जलम्। जलप्राप्तिस्तु समाना इत्यर्थः। जलप्रापकत्वरूपं कार्यं तत्रापि अत्रापि समानम्। तयोर्मध्ये श्रेष्ठता न्यूनता इत्यादिकं न भवति। अत्र शब्दतः न दृश्यते, वाक्ये तु न दृश्यते। अनुभव तादृक्यरूपः। दीक्षितस्य विवरणं किम् अस्ति इति इदानीं पश्यामः। विषयी उपमानभूतं पद्मादि। सत्यं विषयी ह्यः एव मया उक्तं तत्। उपमानं तत् पद्मादिकं, पद्मा चन्द्र इत्यादि। विषयः तदुपमेयभूतं वर्णनीयं मुखादि। विषयः मुखादिकं भवति। उपमेयं विषयिणः रूपेण विषयस्य रञ्जनं रूपकम्। बहु सर्वतया उक्तवान् दीक्षितः। विषयिणः रूपेण अर्थात चन्द्रादिरूपेण विषयस्य मुखादेः रञ्जनं वर्णनं तत् रूपकं भवति। अन्यरूपेण रूपवत्वकरणात्। रूपकम् इति नामकरणं किमर्थं कृतम्? अन्यरूपेण रूपवत्वं क्रियते। मुखं यदस्ति मुखरूपेण न निश्चीयते,
चंद्ररूपेण रूपवत् क्रियते, स्वरूपवत् क्रियते चंद्ररूपेण, अन्यरूपेण रूपवत्वकरणात् रूपकम् तच्च क्वचित् प्रसिद्ध विषयी अभेदे पर्यवसितम् क्वचित् भेदे प्रतीयमाने एव तदीय धर्मारोपमात्रे पर्यवसितम्। सत्यम्। क्वचित् किं भवति, प्रसिद्ध विषयी यः भवति चन्द्रादिः तत् अभेदे पर्यवसितम्, मुखं चन्द्रः इत्यादिषु तथैव अभेदे पर्यवसितम् क्वचित्, क्वचित् स्थले भेदे प्रतीयमाने एव तदीय धर्मारोपमात्रे पर्यवसितम्। सत्यम्। अपरालक्ष्मीः इत्यादिषु साक्षात् लक्ष्मी तु न स्वीकृता, अन्या लक्ष्मी स्वीकृता इति कारणात् लक्ष्मी धर्ममात्रं स्वीकृतम् इत्यर्थः। लक्ष्मी एव न स्वीकृता, अन्या लक्ष्मीः कल्पिता, अर्थात् एतस्यां लक्ष्म्यां ये ये धर्माः आसन् ते अत्रापि दृष्टाः, तस्मात् एषापि अन्या लक्ष्मी साध्वी। तस्मात् तत्र लक्ष्मीत्व आरोपः भवति। क्वचित् भेदः प्रतीयमानः तिष्ठति, भेदः दृश्यमानः तिष्ठति। अस्याः मुखेन्दुना लब्धे नेत्रानन्दे किनिन्दुना, मुखेन्दुः इन्दुः भेदः अस्ति खलु, तथापि मुखे चन्द्रत्वम् आरोपितम्, सः चन्द्र एव न स्वीकृतः। भेदे प्रतीयमाने अपि तदीय धर्मारोपमात्रे पर्यवसितम्। ततश्च रूपकं तावत् द्विविधम्, अभेदरूपकं तादृक्यरूपकं चेति। द्विविधमपि प्रत्येकं त्रिविधं, प्रसिद्ध विषयाधिक्यवर्णनेन न्यूनत्ववर्णनेन अनुभवोक्त्या च, आधिक्यवर्णनेन न्यूनत्ववर्णनेन अनुभवोक्त्या च एवं रूपकं षड्विधम् अस्माभिः प्रदर्शितमेतत्, षड्विधं रूपकम्। अयं हि इत्यादि सार्धश्लोकेन अभेदरूपकाणि अस्याः मुखेन्दुना इत्यादि सार्धश्लोकेन ताद्रूप्यरूपकाणि आधिक्य न्यूनत्वानुभयोक्ति उद्देशक्रम प्राप्ति प्रातिलोम्येन उदाहृतानि। अयं निधूर्जटे साक्षात् येन दग्धा पुरा क्षणात् अयमास्ते विना शम्भुस्तार्कीकं विलोचनं शम्भुर्विश्वमवत्यज्य स्वीकृत्य समदृष्टिताम्। एतत् सार्धश्लोकः खलु, एकः श्लोकः पुनः अर्धभागः, तदेव उक्तं तेन। अयं हि इत्यादि सार्धश्लोकेन अभेदरूपकाणि प्रकारत्रयात्मकानि अस्या मुखेन्दुना इत्यादि सार्धश्लोकेन, तत्रापि तथैव अस्ति सार्धश्लोकः। एकः श्लोकः अर्धश्लोकेन समन्वितः सार्धश्लोकः, सार्धश्लोकेन तादृक्यरूपः। तत्र आधिक्य न्यूनत्वानुभयोक्ति उद्देश क्रम प्राप्ति प्रातिलोम्येन उदाहृतानि। सत्यम्। उदाहरणं किन्तु उल्टा प्रदत्तं दीक्षिते। लक्षणवाक्ये किमस्ति, विषय्यभेदताद्रूप्यरञ्जनं विषयस्य यत् रूपकं तत् त्रिधा आधिक्य न्यूनत्व अनुभय एवमुक्तम्।
इदानीं दृष्टान्तश्लोकः अपि तथैव देयः अस्ति। आधिक्यस्य न्यूनत्वस्य अनुभयत्वस्य दृष्टान्तश्लोकः प्रदेयः, किन्तु तत् प्रातिलोम्येन ततः उल्टा वैपरीत्येन प्रदत्तम्। उदाहरणश्लोकः तथा प्रदत्तः। तस्मास्माभिः किं कृतम्? अनुभयं न्यूनत्वम् आधिक्यम्। लक्षणवाक्ये तथा न उक्तम्। लक्षणवाक्ये रूपकं तत्त्रिधा आधिक्यन्यूनत्वानुभयोक्तिभिः। अस्माभिः उल्टा इदानीम् आधिक्यन्यूनत्व अनुभय, अन्यथा समन्वयः न भवति। श्लोकः तेन केनचित् कारणेन उल्टा प्रदत्तः, विन्यासः उल्टा कृतः। आधिक्य न्यूनत्वानुभयोक्ति उद्देशक्रमः नाम ऑर्डर क्रमशः तत् प्रातिलोम्येन वैपरीत्येन। लक्षणवाक्ये किञ्चित् ऑर्डर स्वीकृतं, किन्तु दृष्टान्तश्लोकविन्यासकाले वैपरीत्येन कृतम्। किमर्थं तथा कृतवान्? चन्द्रालोककारः किमपि कृतवान्, मां मा पृच्छ, मया किमपि न जातं। मीमांसाशास्त्रे अस्माकं किञ्चित् अध्ययनं कृतमस्ति। चन्द्रालोककारः तथा विन्यस्तवान्, लक्षणं तथा कृतवान्। न्यूनत्व आधिक्य अनुभयोक्तिभिः। उदाहरणविन्यासकाले उल्टा। चन्द्रालोककारस्य एव यदि अत्र दोषः इति भवता उच्यते तर्हि चन्द्रालोककारः अत्र दूषणीयः। मां मा दूषयतु इत्यर्थः। ये दग्धाः इति विशेषेण वर्णनीये राज्ञी प्रसिद्ध शिवाभेदरञ्जनात् शिवस्य पूर्वावस्थातः वर्णनीय राजभावावस्थायां न्यूनत्वादिक्ययोः अवर्णनाच्च अनुभयाभेदरूपकम् आद्यम्। आद्यं नाम प्रथमं तत् अनुभयाभेदरूपकम्। अस्माभिः तथैव पूर्वं दृष्टं। किमस्ति तत्र? येन दग्धाः इति विशेषणेन वर्णनीये राज्ञी, वर्णनीयः यः प्रकृतः राजा अस्ति तस्मिन् राज्ञी प्रसिद्ध शिवाभेद अनुरञ्जनात्, प्रसिद्ध शिवाभेद वर्णनात् प्रसिद्धः यः शिवः अस्ति तत् अभेद वर्णनात् शिवस्य पूर्वावस्थातः वर्णनीय राजभावावस्थायां न्यूनत्व आधिक्ययोः अवर्णनात्। शिवः यः अस्ति स एव सम्प्रति राजा इति कल्पितः अस्ति खलु। तदेव कथयति शिवस्य पूर्वावस्थातः कैलासादिप्रदेशे यः सः पूर्वम् आसीत् तदवस्थापेक्षया वर्णनीय राजभाव अवस्थायां, राजभावः नाम राजत्वं, तदवस्थायां वर्णनीयः यः राजा अस्ति तदवस्थायां न्यूनत्व आधिक्ययोः अवर्णनात् अनुभयाभेदरूपकम्। न्यूनत्वम् आधिक्यं किमपि न वर्णितं तत्र, अनुभयम्। तस्मात् तृतीयलोचनप्रहाणोक्त्या पूर्वावस्थातः न्यूनता प्रदर्शनात् न्यूनाभेदरूपकं द्वितीयम्। तृतीयलोचनप्रहाणोक्त्या, प्रहाणं नाम त्यागः,
तृतीयलोचन प्रहाण उक्त्या तृतीयनेत्र त्यागस्य वचनेन कथनेन किं जातं पूर्वावस्थातः न्यूनता प्रदर्शनं कृतं राजावस्थायां न्यूनत्वं प्रदर्शितं तस्मात् न्यूनाभेदरूपकम् न्यूनत्ववर्णनम् अपि अभेददार्ढ्यापादकत्वात् चमत्कारी न्यूनत्ववर्णनमपि अभेदं दर्शयति इति कारणात् चमत्कारकारी भवति किमस्ति दीक्षितस्य संशयः इत्थमस्ति भवद्भिः यदि ज्ञायते तर्हि गृह्णन्तु राज्ञः वर्णनं क्रियते तत्र शिवः वर्णनार्थम् एक्स्ट्रा स्वीकृतः इदानीं प्रश्नः भवति द्वारं मया सुन्दरं कर्तव्यमस्ति पुष्पमालिकां स्वीकृतवान् तदा यदि द्वारं सुन्दरमिति न अनुभूयते पुष्पमेव सुन्दरमित्यनुभूयते चेत् पुष्पमालिकया किम् न्यूनाभेदरूपकं नाम किं जातं वर्णनीयः राजा यः अस्ति अस्यैव न्यूनत्वं गुणदृष्ट्या तर्हि वर्णनीये राज्ञी उत्कर्षस्य प्राप्त्यर्थं शिवः स्वीकृतः किन्तु तत् कार्यं न सम्पन्नं चेत् किमर्थं शिवः इति प्रश्नः सम्भवति न भवति वा एवं प्रश्नः भवति तत् परिहारं कृतवान् दीक्षितः न्यूनत्ववर्णनम् अपि न्यूनत्ववर्णनं तत्र दृश्यते चेदपि अभेददार्ढ्य आपादकत्वात् चमत्कार अभेदस्तु तिष्ठति शिवाभेदः अस्ति राजा शिवः इति तु सत्यम् तस्मात् सामान्य मानवत्वरूप अपगमात् शिव धर्म आगमात् शिवाभेदः दृश्यते इति कारणात् तेनैव किञ्चित् चमत्कारः भवति तुलनाम् अत्यन्तं कुर्मश्चेत् किञ्चित् न्यूनता दृश्यते चेदपि शिवाभेदः राज्य सम्पद्यते इति कारणात् चमत्कारकारी सम्यक् उक्तम् विषमदृष्टित्वपरित्यागेन जगद्रक्षकत्वोक्त्या शिवस्य पूर्वावस्थातः वर्णनीय राजभावावस्थायाम् उत्कर्ष विभावनात् अधिकाभेदरूपकं तृतीयं सत्यम् विषमदृष्टित्वपरित्यागेन त्यागपूर्वकं परित्यागपूर्वकं जगद्रक्षकत्व उक्त्या नाम कथनेन वचनेन विश्वम् अवति इत्युक्तमस्ति खलु शम्भुर्विश्वमवत्यद्य स्वीकृत्य समदृष्टिता अवति रक्षति जगद्रक्षति विषमदृष्टित्वपरित्यागेन जगद्रक्षकत्व कथनं कृतं कविना तेन शिवस्य पूर्वावस्थातः वर्णनीय राजभावावस्थायाम् उत्कर्ष विभावनात् अधिकाभेदरूपकम् कैलासादिस्थले यदा शिवः आसीत् तदप अवस्थापेक्षया राजरूपेण लभ्यमानः यः शिवः अस्ति तस्य उत्कर्षः दृश्यते दृष्टिसाम्यवर्णनात् तस्मात् अधिकाभेदरूपकम् उत्कर्ष विभावनात् नाम उत्कर्षस्य सम्यक् दर्शनात् सम्यक् दृश्यमानत्वात् सम्यक् दर्शनात् अधिकाभेदरूपकं तृतीयम्
एवं उत्तरेषु ताद्रूप्य रूपकोदाहरणेष्वपि क्रमेण अनुभय न्यून अधिक भावाः उन्नेयाः अनेनैव क्रमेण उदाहरणान्तरा। एवं उत्तरेषु अस्माभिः पूर्वं दृष्टमस्ति एतत् अस्यामुखेन्दुना लब्धे नेत्रानन्दे ताद्रूप्यरूपक तत्रापि इंदुः ओरिजिनल चंद्रः मुखेन्दुः अन्यः चंद्रः। मुखेन्दुः सम्प्रति लब्धः अस्ति तस्मात् तेन इंदुना किम् इति पृच्छन् अस्ति। तत्र चन्द्रद्वयं कल्प्यमानमस्ति स्पष्टं तस्मात् ताद्रूप्यरूपकं। किन्तु द्वयोश्चन्द्रयोः न्यूनत्वम् अथवा उत्कर्षं वा कवि शब्दतः न उक्तवान्, किमपि न उक्तवान्। अनुभयताद्रूप्यरूपक साध्वीयम् अपरा लक्ष्मी असुधा सागरोदिता इति श्लोके साध्वी वर्ण्यमाना अस्ति, सा अपरा लक्ष्मी इत्युक्तं। ताद्रूप्यरूपकमेव जातं पुनः। किन्तु लक्ष्मी विष्णुभार्यारूपेण या आसीत् सा एव सम्प्रति इति न उक्तम्। अपरा लक्ष्मी सा इति न उक्तम्, अपरा लक्ष्मी। किन्तु अस्याः स्थितिः इत्थमस्ति, एषा असुधा सागरोदिता। सुधासागरोदिता नास्ति, सुधासमुद्रतः न उत्पन्ना एषा। इति कारणात् अत्र वर्ण्यमानायाः साध्वीरूपलक्ष्म्याः गुणे न्यूनत्वम्। सुधासमुद्रे उत्पन्ना खलु ओरिजिनल सा लक्ष्मी, नारायणस्य भार्या। तद्वत् नास्ति अन्या लक्ष्मी, सेकेंडरी लक्ष्मी। तस्मात् न्यूनताद्रूप्यरूपकम्। अयं कलङ्किनश्चन्द्रात् मुखचन्द्रोति उच्यते। तत्तु स्पष्टमेव अस्ति। कलङ्की चन्द्रः प्रसिद्धः यः अस्ति, ततः अयं मुखचन्द्रः अतिरिच्यते, उत्कृष्टो भवति। स्पष्टमुक्तं सः कलङ्की, एषः शुद्धः। तस्मात् वर्णनीय मुखचन्द्रावस्थायामेव उत्कर्षः। ओरिजिनल चन्द्रावस्थायां कलङ्कस्य वर्णनात् अधिकताद्रूप्यरूपकम्। अनेन एवं उत्तरेषु ताद्रूप्यरूपकोदाहरणेष्वपि क्रमेण अनुभय न्यून अधिक भावा। अनुभयत्वम् अधिकत्वं न्यूनत्वम् अधिकत्वं। तत्र भावशब्देन त्वप्रत्ययः त्वतलौ, तस्य भावस्त्वतलौ विद्यते खलु। तस्मात् दीक्षिते भावशब्दप्रयोगः कृतः। रामभावः इत्यपि प्रयोगः शक्यः। रामत्वं समानम्। अनुभयभावः अधिकभावः न्यूनभावः। अनुभयत्वम् अधिकत्वं न्यूनत्वं। ते भावाः उन्नेयाः, अर्थात् अस्माभिः ऊहनीयाः, कल्पनीयाः। उन्नेयाः नाम स्वयं ऊह्याः। अनेनैव क्रमेण उदाहरणान्तराणि। अनेन क्रमेण इदानीम् अन्यानि उदाहरणानि। चन्द्रज्योत्स्ना विशदपुलिने सैकतेऽस्मिन् सरैवाः वादद्यूतं चिरतरमभूत् सिद्धयूनोः कयोश्चित् एको वक्ति प्रथमनिहतं कैटभं कंसमन्यः सत्वं तत्त्वं कथय भगवन् को हतस्तत्र पूर्वम्। बहु सम्यक् अस्ति। कः कृतवान् न ज्ञायते। बहु सम्यक् अस्ति।
किम? हाँ, अयम ही धूर्जटि साक्षात्। हाँ, अयम ही धूर्जटि इत्यत्र न्यूनम् आधिक्यं किमपि नास्ति। तत्र विशेषणशब्दः यः वर्तते तमाश्रित्य वर्तते, न्यूनं वा आधिक्यं वा। असुधासागरोदिता, पश्यतु, अपरा लक्ष्मीः असुधासागरोदिता, यत्र विशेषणशब्दः वर्तते तेन तद् गम्यते। न्यूनत्वं वा आधिक्यं वा अस्ति, तेन शब्देन गम्यते। अत्र तादृशशब्दः नास्ति। येन दग्धाः पुरः क्षणाः, समानता अन्वयः। आवश्यकता नास्ति, कविः उक्तवान्। पुनः तत्र संशयस्य आस्पदमेव नास्ति। अयं शम्भुः इति चेत् तत्र कोऽपि शम्भुः सुतः अयं कः इति कोऽपि न पृच्छति, मा पृच्छतु, अयं साक्षात् शम्भुः इति दार्ढ्यापादकं च। इदानीं किं जातं? सरयू इति काचित् नदी अयोध्यापुरप्रदेशः एतस्याः तीरे एव अस्ति। अयोध्या सरयिवाः तत्र चन्द्रज्योत्स्ना विशदपुलिने चन्द्रज्योत्स्नावत् चन्द्रप्रकाशवत् शुद्ध पुलिनयुक्ते शुद्ध सैकतयुक्ते शुद्ध पुलिनयुक्ते सैकते। एतत् किमर्थमेव उक्तवान्? सैकते नाम सिकतयुक्ते तीरे, तीरे इत्येव वक्तव्यम्। सरयिवाः तीरे, अस्मिन् तीरे कयोश्चित् सिद्धयूनोः चिरतरं वादद्यूतम् अभूत्। कौचित् सिद्धयुवान्, सिद्धः इति देवजाति, देवजाति प्रभेदः। देवः, यक्षः, किन्नरः एवं भवति खलु, तथैव सिद्धः, सिद्धयुवान्। देवेषु अपि जातयः सन्ति। सिद्धयुवकौ द्वौ तरुणौ, तयोः महान् कलहः वादः जातः सरयिवाः तीरे। चिरतरं बहु दीर्घकालपर्यन्तं वादद्यूतम् अभवत्। द्यूतवत् वादः, तत् कलहः इत्यर्थः। वादद्यूतं चिरतरं अभूत् सिद्धयूनो कयोश्चित्, कयोश्चित् सिद्धयूनो यूनोः सिद्ध युवकयोः वादः आसीत् सरयूतीरे। व्याकरणशास्त्रमाश्रित्य वा वेदान्तशास्त्रमाश्रित्य वा वादस्तु महान् कृतः ताभ्याम्। एकः उक्तवान्, एकः सिद्धः उक्तवान्, एको वक्ति एकः वदति। किं वदति? प्रथमं निहतं कैटभं कंसमन्ये। एकः विष्णुना पूर्वं कैटभः हतः इति वदति। विष्णुः पूर्वं कैटभं मारितवान् इति एकः उक्तवान्। अपरः उक्तवान्, न न न न, कंसं मारितवान् विष्णुः पूर्वम्। अन्यः कंसं वक्ति, प्रथम निहतं कंसं वक्ति, पूर्वं मारितं, पूर्वं मृतं कंसं वक्ति। कंसः प्राक् मृतः विष्णुना। कः पूर्वं मृतः? कैटभो वा कंसो वा? न ज्ञायते भवद्भिः ज्ञायते वा? कैटभः पूर्वं मृतो वा कंसो?
पंडितानामपि न देवजाति प्रभेदः सिद्धः इति तयोः वादः अस्माभिरपि न ज्ञायते कः प्रथमं मृतः स्यात्। भवद्भिः वक्तुं शक्यते कैटभः पूर्वं मृतो वा कंसः पूर्वं मृतो वा। कंसः अन्यः कंसं वक्ति सिद्धः भवदुक्तमेव सः उक्तवान् किन्तु अन्यः नाङ्गीकृतवान् खलु तदपि चिरतरं वादद्यूतं बहु दीर्घकालपर्यन्तं जातं युक्तयः प्रदर्शिताः एवमेव समाप्तिः अभवत्। तदा किं जातं तत्र कश्चन राजा दृष्टः तौ द्वौ अपि गत्वा वदतः हे भगवन् हे पूज्य आदरणीय राजन् इत्यर्थः सत्वं सः त्वं तत्त्वं कथय यथार्थं कथय वदतु तत्र कः पूर्वं हतः पूर्वं कः हतः सः त्वं वद। किमुक्तं जातं तर्हि कैटभः पूर्वं मारितो वा कंसः पूर्वं मारितो वा इति सः त्वं वद। राजानं प्रति उक्तवन्तौ किमुक्तं स्यात् तर्हि त्वमेव निर्णायकः ग्रन्थं ते तत्र भिन्नतया लभ्यते ग्रन्थप्रमाणपूर्वकं कथयामश्चेत् कः पूर्वं निहतः त्वमेव वद इति नृपं प्रति उक्तवन्तः। सत्वं तत्त्वं कथय सः त्वं तत्त्वं नाम यथार्थं कथय वद तत्र कः पूर्वं हतः। राजा विष्णुः भवान् विष्णुः इति सम्बोध्य उक्तम्। विष्णुरेव मारितवान् खलु स एव सम्प्रतिज्ञापयति चेत् तत् फैनलैस् भवति इत्यर्थः एवमेव एतत् इति समाप्तिं प्राप्नोति अन्यथा न समाप्तिं प्राप्नोति। कैटभं भवान् पूर्वं मारितवान् वा कंसं भवान् एव वद। अन्ये ब्रुवन्ति चेत् किं भवति करुणाकर्णिकया श्रुत्वा कथयन्ति इति भवति प्रामाण्यबुद्धिः न भवति। ब्रह्मा भवतु शिवः बृहस्पतिः सरस्वती या कपि तत् सेकेण्डरी सोर्स् भवति। तस्मात् साक्षात् विष्णुमेव पृच्छामः वयं भवान् विष्णुः सत्वं तत्त्वं कथय भगवन् को हतस्तत्र पूर्वम् कैटभः वा तर्हि सः किमुक्तवान् तर्हि उत्तरं किमुक्तवान् श्लोके तु न कैटभः पूर्वं मृतो वा कंसः पूर्वं मृतो वा। अहम् एवं चिन्तयामि सः विष्णुरूपेण वर्ण्यमानः राजा प्रायः कैटभः पूर्वं मृतः इति उक्तवान्। तर्हि कैटभस्य काल कृतयुगं कंसस्य काल द्वापरयुगं कृतयुगं त्रेतायुगं द्वापरयुगं परं खलु तथा स्यात्।